अथ श्रीराम अष्टकम्। भजे विशेषसुन्दरं समस्तपापखण्डनं स्वभक्तचित्तरञ्जनं सदैव रामं द्वयं जटाकलापशोभितं समस्तपापनाशकं स्वभक्तभीतिभञ्जनं भजेह रामं द्वयं निजस्वरूपबोधकं कृपाकरं भवापहं समं शिवं निरञ्जनं भजेह रामं द्वयं सह प्रपञ्चकल्पितं है नामरूपवास्तवं निराकृतिं निरामयं भजेह रामं द्वयं निष्प्रपञ्चनिर्विकल्पनिर्मलं निरामयं चिदेकरूपसन्ततं भजेह रामं द्वयं भवाब्धिपोतरूपकं है शेषदेहकल्पितं गुणाकरं कृपाकरं भजेह रामं द्वयं महावाक्यबोधकैर्विराजमानवाक्यपदैः परं ब्रह्म सद्व्यापकं भजेह रामं द्वयं शिवप्रदं सुखप्रदं भवच्छिदं भ्रमापहं विराजमानदेशिकं भजेह रामं द्वयं रामाष्टकं पठति यः सुखदं सुपुण्यं व्यासेन भासितमिदं शृणुते मनुष्यः वेद्यां श्रियः विपुलसौख्यमनन्तकीर्तिं सम्प्राप्य देहविलये लभते च मोक्षम्। भजे विशेषसुन्दरं समस्तपापखण्डनं स्वभक्तचित्तरञ्जनं सदैव रामं द्वयं जटाकलापशोभितं समस्तपापनाशकं स्वभक्तभीतिभञ्जनं भजेह रामं द्वयं निजस्वरूपबोधकं कृपाकरं भवापहं समं शिवं निरञ्जनं भजेह रामं द्वयं सह प्रपञ्चकल्पितं है नामरूपवास्तवं निराकृतिं निरामयं भजेह रामं द्वयं निष्प्रपञ्चनिर्विकल्पनिर्मलं निरामयं चिदेकरूपसन्ततं भजेह रामं द्वयं भवाब्धिपोतरूपकं है शेषदेहकल्पितं गुणाकरं कृपाकरं भजेह रामं द्वयं महावाक्यबोधकैर्विराजमानवाक्यपदैः परं ब्रह्म सद्व्यापकं भजेह रामं द्वयं शिवप्रदं सुखप्रदं भवच्छिदं भ्रमापहं विराजमानदेशिकं भजेह रामं द्वयं रामाष्टकं पठति यः सुखदं सुपुण्यं व्यासेन भासितमिदं शृणुते मनुष्यः वेद्यां श्रियः विपुलसौख्यमनन्तकीर्तिं सम्प्राप्य देहविलये लभते च मोक्षम्। भजे विशेषसुन्दरं समस्तपापखण्डनं स्वभक्तचित्तरञ्जनं सदैव रामं द्वयं जटाकलापशोभितं समस्तपापनाशकं स्वभक्तभीतिभञ्जनं भजेह रामं द्वयं निजस्वरूपबोधकं कृपाकरं भवापहं समं शिवं निरञ्जनं भजेह रामं द्वयं सह प्रपञ्चकल्पितं है नामरूपवास्तवं निराकृतिं निरामयं भजेह रामं द्वयं निष्प्रपञ्चनिर्विकल्पनिर्मलं निरामयं चिदेकरूपसन्ततं भजेह रामं द्वयं भवाब्धिपोतरूपकं है शेषदेहकल्पितं गुणाकरं कृपाकरं भजेह रामं द्वयं महावाक्यबोधकैर्विराजमानवाक्यपदैः परं ब्रह्म सद्व्यापकं भजेह रामं द्वयं शिवप्रदं सुखप्रदं भवच्छिदं भ्रमापहं विराजमानदेशिकं भजेह रामं द्वयं रामाष्टकं पठति यः सुखदं सुपुण्यं व्यासेन भासितमिदं शृणुते मनुष्यः
वेद्यां श्रियः विपुलसौख्यमनन्तकीर्तिं सम्प्राप्य देहविलये लभते च मोक्षम्। भजे विशेषसुन्दरं समस्तपापखण्डनं स्वभक्तचित्तरञ्जनं सदैव रामं द्वयं जटाकलापशोभितं समस्तपापनाशकं स्वभक्तभीतिभञ्जनं भजेह रामं द्वयं निजस्वरूपबोधकं कृपाकरं भवापहं समं शिवं निरञ्जनं भजेह रामं द्वयं सह प्रपञ्चकल्पितं है नामरूपवास्तवं निराकृतिं निरामयं भजेह रामं द्वयं निष्प्रपञ्चनिर्विकल्पनिर्मलं निरामयं चिदेकरूपसन्ततं भजेह रामं द्वयं भवाब्धिपोतरूपकं है शेषदेहकल्पितं गुणाकरं कृपाकरं भजेह रामं द्वयं महावाक्यबोधकैर्विराजमानवाक्यपदैः परं ब्रह्म सद्व्यापकं भजेह रामं द्वयं शिवप्रदं सुखप्रदं भवच्छिदं भ्रमापहं विराजमानदेशिकं भजेह रामं द्वयं रामाष्टकं पठति यः सुखदं सुपुण्यं व्यासेन भासितमिदं शृणुते मनुष्यः वेद्यां श्रियः विपुलसौख्यमनन्तकीर्तिं सम्प्राप्य देहविलये लभते च मोक्षम्। भजे विशेषसुन्दरं समस्तपापखण्डनं स्वभक्तचित्तरञ्जनं सदैव रामं द्वयं जटाकलापशोभितं समस्तपापनाशकं स्वभक्तभीतिभञ्जनं भजेह रामं द्वयं निजस्वरूपबोधकं कृपाकरं भवापहं समं शिवं निरञ्जनं भजेह रामं द्वयं सह प्रपञ्चकल्पितं है नामरूपवास्तवं निराकृतिं निरामयं भजेह रामं द्वयं निष्प्रपञ्चनिर्विकल्पनिर्मलं निरामयं चिदेकरूपसन्ततं भजेह रामं द्वयं भवाब्धिपोतरूपकं है शेषदेहकल्पितं गुणाकरं कृपाकरं भजेह रामं द्वयं महावाक्यबोधकैर्विराजमानवाक्यपदैः परं ब्रह्म सद्व्यापकं भजेह रामं द्वयं शिवप्रदं सुखप्रदं भवच्छिदं भ्रमापहं विराजमानदेशिकं भजेह रामं द्वयं रामाष्टकं पठति यः सुखदं सुपुण्यं व्यासेन भासितमिदं शृणुते मनुष्यः वेद्यां श्रियः विपुलसौख्यमनन्तकीर्तिं सम्प्राप्य देहविलये लभते च मोक्षम्। भजे विशेषसुन्दरं समस्तपापखण्डनं स्वभक्तचित्तरञ्जनं सदैव रामं द्वयं जटाकलापशोभितं समस्तपापनाशकं स्वभक्तभीतिभञ्जनं भजेह रामं द्वयं निजस्वरूपबोधकं कृपाकरं भवापहं समं शिवं निरञ्जनं भजेह रामं द्वयं सह प्रपञ्चकल्पितं है नामरूपवास्तवं निराकृतिं निरामयं भजेह रामं द्वयं निष्प्रपञ्चनिर्विकल्पनिर्मलं निरामयं चिदेकरूपसन्ततं भजेह रामं द्वयं भवाब्धिपोतरूपकं है शेषदेहकल्पितं गुणाकरं कृपाकरं भजेह रामं द्वयं महावाक्यबोधकैर्विराजमानवाक्यपदैः परं ब्रह्म सद्व्यापकं भजेह रामं द्वयं शिवप्रदं सुखप्रदं भवच्छिदं भ्रमापहं विराजमानदेशिकं भजेह रामं द्वयं रामाष्टकं पठति यः सुखदं सुपुण्यं
व्यासेन भासितमिदं शृणुते मनुष्यः वेद्यां श्रियः विपुलसौख्यमनन्तकीर्तिं सम्प्राप्य देहविलये लभते च मोक्षम् भजे विशेषसुन्दरं समस्तपापखण्डनं स्वभक्तचित्तरञ्जनं सदैव रामं द्वयं जटाकलापशोभितं समस्तपापनाशकं स्वभक्तभीतिभञ्जनं भजेह रामं द्वयं निजस्वरूपबोधकं कृपाकरं भवापहं समं शिवं निरञ्जनं भजेह रामं द्वयं सह प्रपञ्चकल्पितं है नामरूपवास्तवं निराकृतिं निरामयं भजेह रामं द्वयं निष्प्रपञ्चनिर्विकल्पनिर्मलं निरामयं चिदेकरूपसन्ततं भजेह रामं द्वयं भवाब्धिपोतरूपकं है शेषदेहकल्पितं गुणाकरं कृपाकरं भजेह रामं द्वयं महावाक्यबोधकैर्विराजमानवाक्यपदैः परं ब्रह्म सद्व्यापकं भजेह रामं द्वयं शिवप्रदं सुखप्रदं भवच्छिदं भ्रमापहं विराजमानदेशिकं भजेह रामं द्वयं रामाष्टकं पठति यः सुखदं सुपुण्यं व्यासेन भासितमिदं शृणुते मनुष्यः वेद्यां श्रियः विपुलसौख्यमनन्तकीर्तिं सम्प्राप्य देहविलये लभते च मोक्षम् भजे विशेषसुन्दरं समस्तपापखण्डनं स्वभक्तचित्तरञ्जनं सदैव रामं द्वयं जटाकलापशोभितं समस्तपापनाशकं स्वभक्तभीतिभञ्जनं भजेह रामं द्वयं निजस्वरूपबोधकं कृपाकरं भवापहं समं शिवं निरञ्जनं भजेह रामं द्वयं सह प्रपञ्चकल्पितं है नामरूपवास्तवं निराकृतिं निरामयं भजेह रामं द्वयं निष्प्रपञ्चनिर्विकल्पनिर्मलं निरामयं चिदेकरूपसन्ततं भजेह रामं द्वयं भवाब्धिपोतरूपकं है शेषदेहकल्पितं गुणाकरं कृपाकरं भजेह रामं द्वयं महावाक्यबोधकैर्विराजमानवाक्यपदैः परं ब्रह्म सद्व्यापकं भजेह रामं द्वयं शिवप्रदं सुखप्रदं भवच्छिदं भ्रमापहं विराजमानदेशिकं भजेह रामं द्वयं रामाष्टकं पठति यः सुखदं सुपुण्यं व्यासेन भासितमिदं शृणुते मनुष्यः वेद्यां श्रियः विपुलसौख्यमनन्तकीर्तिं सम्प्राप्य देहविलये लभते च मोक्षम् भजे विशेषसुन्दरं समस्तपापखण्डनं स्वभक्तचित्तरञ्जनं सदैव रामं द्वयं जटाकलापशोभितं समस्तपापनाशकं स्वभक्तभीतिभञ्जनं भजेह रामं द्वयं निजस्वरूपबोधकं कृपाकरं भवापहं समं शिवं निरञ्जनं भजेह रामं द्वयं सह प्रपञ्चकल्पितं है नामरूपवास्तवं निराकृतिं निरामयं भजेह रामं द्वयं निष्प्रपञ्चनिर्विकल्पनिर्मलं निरामयं चिदेकरूपसन्ततं भजेह रामं द्वयं भवाब्धिपोतरूपकं है शेषदेहकल्पितं गुणाकरं कृपाकरं भजेह रामं द्वयं महावाक्यबोधकैर्विराजमानवाक्यपदैः परं ब्रह्म सद्व्यापकं भजेह रामं द्वयं शिवप्रदं सुखप्रदं भवच्छिदं भ्रमापहं विराजमानदेशिकं भजेह रामं द्वयं
रामाष्टकं पठति यः सुखदं सुपुण्यं व्यासेन भासितमिदं शृणुते मनुष्यः वेद्यां श्रियः विपुलसौख्यमनन्तकीर्तिं सम्प्राप्य देहविलये लभते च मोक्षम् भजे विशेषसुन्दरं समस्तपापखण्डनं स्वभक्तचित्तरञ्जनं सदैव रामं द्वयं जटाकलापशोभितं समस्तपापनाशकं स्वभक्तभीतिभञ्जनं भजेह रामं द्वयं निजस्वरूपबोधकं कृपाकरं भवापहं समं शिवं निरञ्जनं भजेह रामं द्वयं सह प्रपञ्चकल्पितं है नामरूपवास्तवं निराकृतिं निरामयं भजेह रामं द्वयं निष्प्रपञ्चनिर्विकल्पनिर्मलं निरामयं चिदेकरूपसन्ततं भजेह रामं द्वयं भवाब्धिपूतरूपकं है शेषदेहकल्पितं गुणाकरं कृपाकरं भजेह रामं द्वयं महावाक्यबोधकैर्विराजमानवाक्यपदैः परं ब्रह्म सद्व्यापकं भजेह रामं द्वयं शिवप्रदं सुखप्रदं भवच्छिदं भ्रमापहं विराजमानदेशिकं भजेह रामं द्वयं रामाष्टकं पठति यः सुखदं सुपुण्यं व्यासेन भासितमिदं शृणुते मनुष्यः वेद्यां श्रियः विपुलसौख्यमनन्तकीर्तिं सम्प्राप्य देहविलये लभते च मोक्षम् भजे विशेषसुन्दरं समस्तपापखण्डनं स्वभक्तचित्तरञ्जनं सदैव रामं द्वयं जटाकलापशोभितं समस्तपापनाशकं स्वभक्तभीतिभञ्जनं भजेह रामं द्वयं निजस्वरूपबोधकं कृपाकरं भवापहं समं शिवं निरञ्जनं भजेह रामं द्वयं सह प्रपञ्चकल्पितं है नामरूपवास्तवं निराकृतिं निरामयं भजेह रामं द्वयं निष्प्रपञ्चनिर्विकल्पनिर्मलं निरामयं चिदेकरूपसन्ततं भजेह रामं द्वयं भवाब्धिपूतरूपकं है शेषदेहकल्पितं गुणाकरं कृपाकरं भजेह रामं द्वयं महावाक्यबोधकैर्विराजमानवाक्यपदैः परं ब्रह्म सद्व्यापकं भजेह रामं द्वयं शिवप्रदं सुखप्रदं भवच्छिदं भ्रमापहं विराजमानदेशिकं भजेह रामं द्वयं रामाष्टकं पठति यः सुखदं सुपुण्यं व्यासेन भासितमिदं शृणुते मनुष्यः वेद्यां श्रियः विपुलसौख्यमनन्तकीर्तिं सम्प्राप्य देहविलये लभते च मोक्षम्